శ్రీ వెంకటేశ్వర సహస్రనామ స్తోత్రం. శ్రీ వశిష్ఠ ఉవాచ భగవన్ కేన విధినా నామాభిర్వేంకటేశ్వరం పూజయామాసా తం దేవం బ్రహ్మంతు కమలైః శుభైః పృచ్ఛామి తాని నామాని గుణయోగపరాణి కిం ముఖ్యవృత్తిని కిం బ్రూహి లక్షకాణ్యథవా హరేః. నారద ఉవాచ నామాన్యనంతాని హరేః గుణయోగాని కానిచిత్ ముఖ్యవృత్తిని చాన్యాని లక్షకాణ్యపరాణి చ పరమార్థైః సర్వశబ్దైరేకో జ్ఞేయః పరః పుమాన్ ఆదిమధ్యాంతరహితః త్వవ్యక్తోऽనంతరూపభృత్ చంద్రార్కవక్ష్నివాయువ్యోదిగ్రహరాకర్షణినభో అన్వయవ్యతిరేకాభ్యం సంతి నో సంతి యన్మతేః. తస్య దేవస్య నామ్నం హి పారం గంతుం హి కః క్షమః తదాపి చాభిధానాని వెంకటేశస్య కానిచిత్. బ్రహ్మగీతాని పుణ్యాని తాని వక్ష్యామి సువ్రత యదుచ్చారణమంత్రేణ విముక్తాగః పరం వ్రజేత్. వెంకటేశస్య నామ్నా హి సహస్రస్య ఋషిర్విధిః ఛందోనుష్ఠుప్ తథా దేవః శ్రీవత్సాంకో రమాపతిః. బీజభూతస్తదంకారో హ్రీం క్లీం శక్తిశ్చ కీలకం. ఓం నమో వెంకటేశాయోత్యాదిర్మంత్రోత్ర కజ్యతే. బ్రహ్మాండగర్భః కవచమంత్రం చక్రగదాధరః వినియోగోభీష్టసిద్ధౌ హృదయం సామగాయనః. అస్య శ్రీ వెంకటేశ సహస్రనామ స్తోత్ర మహామంత్రస్య బ్రహ్మా ఋషిః అనుష్టుప్ ఛందః. శ్రీవత్సాంకో రమాపతిర్దేవత. ఓం బీజం హ్రీం శక్తిః క్లీం కీలకం బ్రహ్మాండగర్భ ఇతి కవచం. చక్రగదాధర ఇత్యస్త్రం సామగానమితి హృదయం. ఓం నమో వెంకటేశాయోత్యాదిర్మంత్రః శ్రీవేంకటేశప్రీత్యర్థే జపే వినియోగః. ధ్యానం భాస్వచంద్రమసౌ యదీయనయనే భార్యా యదీయరమా యస్మాద్విశ్వసృడోప్యభూద్యమికులం యధ్యానయుక్తం సదా నాథయో జగతాం నగేంద్రదుహితిర్నాథోపి యద్భక్తిమాన్ తాతయో మదనస్య యో దురితాః తం వెంకటేశం భజే. ఊర్ధ్వౌ హస్తౌ యదీయౌ సురరిపుదళనే బిభ్రతౌ శంఖచక్రే సేవ్యావంగ్రి స్వకీయబిదధరౌ దక్షిణో యస్య పాణిః తావన్మాత్రం భవాబ్ధిం గమయతి భజతామూరుగో వామపాణిః. శ్రీవత్సాంకచ్చ లక్ష్మీర్యదురసి లసతస్థం భజే వెంకటేశం ఇతి ధ్యాన వెంకటేశం శ్రీవత్సాంకం రమాపతిం. వెంకటేశో విరూపాక్ష ఇత్యారభ్య జపేత్క్రమాత్. వెంకటేశో విరూపాక్షో విశ్వేశో విశ్వభావనః విశ్వసృక్ విశ్వసంహర్త విశ్వప్రాణో విరాడ్వపుః. శేషాద్రినిలయో శేషభక్త దుఃఖప్రణాశనః శేషస్తుత్యః శేషసాయి విశేషజ్ఞో విభుః స్వభుః. విష్ణుర్జిష్ణుశ్చ వర్తిష్ఠిరుత్స విష్ణుః సహిష్ణుకః భ్రాజిష్ణుశ్చ గ్రసిష్ణుశ్చ వర్తిష్ణుశ్చ భరిష్ణుకః. కాలయంత కాలగోప్త కాలః
कालान्तकोकिलः कालगम्यः कालकण्ठवन्द्यः कालकालेश्वरः शम्भुः स्वयंभूरम्भोजनाभिस्तम्भितवारिधिः अम्बोधिनन्दिनी जानिः सोणाम्भोजपदप्रभः कम्बुग्रीवः शम्बारारिरूपः शम्बरजेक्षणः बिम्बाधरो बिम्बरूपी प्रतिबिम्बक्रियातिगः गुणवान् गुणगम्यच्च गुणातीतो गुणप्रियः दुर्गुणध्वंसकृत्सर्वसुगुणो गुणभासकः परेशः परमात्मा च परं ज्योतिः परागतिः परं पदं वियद्वासाः पारम्पर्यशुभप्रदः ब्रह्माण्डगर्भो ब्रह्मण्यो ब्रह्मसृट् ब्रह्मबोधितः ब्रह्मस्तुत्यो ब्रह्मवादी ब्रह्मचर्यपरायणः सच्चव्रतार्धसन्तुष्टः सच्चरूपी वृषाङ्गवान् सोमकप्राणहारी चानितां न योद्धि सञ्चरः देवासुरवरस्तुत्यः पतन्मन्दरधारकः धन्वन्तरिः कच्छपाङ्गः पयोनिधि विमन्धकः अमरामृतसन्धाता धृतसम्मोहिनी वपुः हरमोहकमायावी रक्षः सन्दोहभञ्जनः हिरण्याक्षाविदारे च यज्ञो यज्ञविभावनः यज्ञीवोर्वी समुद्धार्ता लीलाक्रोडः प्रतापवान् दण्डकासुरविध्वंसी वक्रदंष्ट्रः क्षमाधरः गन्धर्वशापहरणः पुण्यगन्धो विचक्षणः कराळवक्त्रः सोमार्कनेत्रः षट्गुणवैभवः श्वेतघेणी घर्नितभूर्घुर्घुरध्वनि विभ्रमः द्राघिया नीलकेशी च जागृदम्बुजलोचनः घृणावान् घृणिसम्मोहो महाकालाग्निदीधितिः ज्वालाकराळवदनो मोहोल्काकुलवीक्षणः सटानिर्भिन्नमेघौघा दंष्ट्रारुग्व्याप्तदिक्तटः उच्छ्वासकृष्णभूतेशो निःश्वासत् यक्तविश्वसृट् अन्तर्गर्भमज्जगद्गर्भोऽनन्तो ब्रह्मकपालहृत् उग्रो वीरो महाविष्णुः ज्वलनः सर्वतोमुखः नृसिंहो भीषणो भद्रो मृत्युः सनातनः सभासम्भोद्भवो भीमः शिरोमाली महेश्वरः द्वादशादित्यचूडालः कल्पधूमसटाच्छविः हिरण्यकोरस्थलभिन्ननखः सिंहमुखो नघः प्रह्लादवरदो धीमान् भक्तसङ्घप्रतिष्ठितः ब्रह्मरुद्रादिसंसेव्यः सिद्धः साध्य प्रपूजितः लक्ष्मीनृसिंहो देवेशो जालाजिह्वान्त्रमालिकः खड्गी खेटी महेश्वासी कपाली मुसलीहली पासीशूली महाबाहुर्ज्वरग्नो रोगलुण्ठुकः मौञ्जीयुक्छात्रको दण्डी कृष्णाजिनधरो वटुः अधीतवेदो वेदान्तोद्धारको ब्रह्मनैष्टिकः अहीनशयनप्रीतः आदितेयो नघो हरिः संवित्प्रियसंवेद्यो बलिवेश्म
प्रतिष्ठितः बलिक्षालितपादाब्जो विन्ध्यावलि विमानितः त्रिपादभूमिस्वीकर्ता विश्वरूप प्रदर्शकः धृतत्रिविक्रमः साङ्घ्रिनखभिन्नाण्ड कर्परः पज्ञातवाहिनीधारा पवित्रत जगत्त्रयः विधिसम्मानितः पुण्यो दैत्ययोद्धा जयोर्जितः सुरराज्यप्रदः सुक्रमदहृत् सुगतीश्वरः जामदग्न्यः कुठारी च कार्तवीर्यविदारणः रेणुकाया शिरोहारी दुष्टक्षत्रियमर्दनः वर्चस्वी दानशीलच्च धनुष्मान् ब्रह्मवित्तमः अच्युतग्रसमग्रच्च नग्रोधो दुष्टनिग्रहः रविवंशसमुद्भूतो राघवो भरताग्रजः कौसल्यातनयो रामो विश्वामित्रप्रियङ्करः ताटकारिः सुबाहुघ्नो बलातिबलमन्त्रवान् अहल्याशापविच्छेदी प्रविष्टजनकालयः स्वयंवरसभासंस्था ईशाचाप प्रभञ्जनः जानकी परिणेता च जनकाधीश संस्तुतः जमदग्नितनूजात योद्धा योध्यादि पाग्रणीः पितृवाक्यप्रतिपालस्त्यक्तराज्यः सलक्षणः ससीतः चित्रकूटस्थो भरताहितराज्यकः काकदर्पप्रहर्ता च दण्डकारण्यवासकः पञ्चवट्यां विहारी च स्वधर्मपरिपोषकः विराद अगस्त्य मुख्यमुनिसम्मानितः पुमान् इन्द्रचापधरः खड्गधरचाक्षयसायकः खरान्तको दूषणारिस्त्रीशिरस्करिपुरुषः ततः शूर्पणखा नासाच्छेत वल्कलधारकः जटावान् पर्णशालास्थो मारीच बलमर्दकः पक्षिराट्कृतसंवादो रवितेज महाबलः शबर्यानीतफलभुग् घनोमत् परितोषितः सुग्रीवाभयदो दैत्यकायक्षेपणभासुरः सप्ततालसमुच्छेत वालिहृत् कपिसंवृतः वायुसूनो कृतासेवस्त्यक्तपम्पः कृशासनः उदन्वत्तीरगः शूरो विभीषणवरप्रदः सेतुकृद्धैत्यः प्राप्तलङ्को लङ्कारवान् स्वयम् अतिकायशिरच्छेद कुम्भकर्णविभेदनः दशकण्ठशिरोध्वंसी जाम्बवत्प्रमुखावृतः जानकीशः सुराध्यक्षः साकेतेशः पुरातनः पुण्यश्लोको वेदवेद्यः स्वामीतीर्थनिवासकः लक्ष्मीसरः केलीलोलो लक्ष्मीशो लोकरक्षकः देवकी गर्भसम्भूतो यशोदेक्षणलालितः वासुदेवकृतस्तोत्रो नन्दगोपमनोहरः चतुर्भुजः कोमलाङ्गो गदावान्निलकुन्तलः पूतना प्राणसंहर्ता तृणावर्त विनाशनः गर्गारोपितनामाङ्को वासुदेवो ह्यधोक्षजः
गोपिकास्तन्यपायी च बलभद्रानुदोच्युतः वयघ्रानखभूषच्च वत्सजित् वत्सवर्धनः क्षीरसारासनरतो दधिभाण्डप्रमर्दनः नवनीतापहर्ता च नीलनीरदभासुरः अभीरदृष्टदौर्जन्यो नीलपद्मनिभाननः मातृदर्शितविश्वास्यः ऊलूखलनिबन्धनः नलकोबरशापान्तो गोधूलुच्छिरिताङ्गकः गोसङ्घरक्षकः श्रीशो बृन्दारण्यनिवासकः वत्सान्तको बकद्वेषी द्वैत्याम्बुदमहानिलः महाजगरचण्डाग्निः शकटप्राणकण्टकः इन्द्रसेव्यः पुण्यगात्रः करजिच्छिण्डदिदीतिः तालपक्वफलासी च काळीयफणिदर्पः नागपत्नी स्तुतिप्रीतः प्रलम्भासुरखण्डनः दावाग्निबलसंहारी फलाहारी गदाग्रजः गोपाङ्गनाचलचोरः पाथोलीला विशारदः वंशीगानप्रवीणच्च गोपीहस्ताम्बुजार्चितः मुनिपत्न्यहृताहारो मुनिश्रेष्ठो मुनिप्रियः गोवर्धनाद्रिसन्धार्ता संक्रन्दनतमोपः सद्युद्यानविलासी च रासक्रीडा परायणः वरुणाभ्यर्चितो गोपीप्रार्थितः पुरुषोत्तमः अक्रूरस्थितिसम्प्रीतः कुब्जायौवनदायकः मुष्टिकोरः प्रहारी च चाणुरोदरधारणः मल्लायुद्धाग्रगण्यच्च पितृबन्धनमोचकः मत्तमातङ्गपञ्चास्यः कंसग्रीवानि कृन्तनः उग्रसेनप्रतिष्ठाता रत्नसिंहासनस्थितः कालनेमिखिलद्वेषी मुचुकुन्दवरप्रदः साल्वसेवितदुर्दर्श राजस्मयनिवारणः रुक्मगर्वापहारी च रुक्मिणी नयनोत्सवः प्रद्युम्नजनकः कामी प्रद्युम्नो द्वारकाधिपः मन्यहर्ता महामायो जम्बवत्कृतसङ्गरः जम्बूनादम्बरधरो गम्यो जम्बवती विभुः कालिन्दी प्रदिता राम केलिर्गुञ्जवतंसकः मन्दारसुमनो भास्वान् शचीशाभीष्टदायकः सत्राजिन्मानसोल्लासे सत्यजानिहि सुभावः शतधन्वहरः सिद्धः पाण्डवप्रियकोत्सवः भद्रप्रियः सुभद्राया भ्राता नाग्नाजिति विभुः किरीटकुण्डलधरः कल्पपल्लवलालितः भैष्मीप्रणयभाषावान् मित्रविन्दाधिपो भयः स्वमूर्तिकेळीसम्प्रीतो लक्ष्मणोदारमानसः प्राग्ज्योतिषाधिपध्वंसी तत्सैन्यान्तकरोऽमृतः भूमिस्थितो भूरिभोगो भूषणाम्बरसंयुतः बहुरामकृताह्लादो गन्धमाल्यानुलेपनः
नारदादृष्टचरितो देवेशो विश्वराट् गुरुः बाणबाहुविदाराच्च तापज्वर विनाशकः उषोद्धर्ष इता व्यक्तः शिववक्तुश्च मानसः महेशज्वरसंस्तुत्यः शीतज्वर भयान्तकः मृगराजोद्धारकच्च प्रौण्डकादिपदोद्यतः विविधार्चलोद्विग्न ब्राह्मणेषु दयापरः जरासन्धबलद्वेषी कैसीदैश्च भयङ्करः चक्रीदैत्यान्तकः सभ्यो राजबन्धविमोचकः राजसूयहविर्भोक्ता स्निग्धाङ्गः शुभलक्षणः भीष्मध्येयो भक्तवत्स्यो भीमपूज्यो दयानिधिः दन्तवक्त्र शिरच्छेद कृष्णः कृष्णसखः स्वराट् वैजन्ती प्रमोदी च बर्हिबर्ह विभूषणः पार्थकौरवसन्धानकारी दुःशासनान्तकः बुद्धो विशुद्धः सर्वज्ञः क्रतुहिंसाविनिन्दकः त्रिपुरश्रीमानभङ्गः सर्वशास्त्रविशारदः निर्विकारो निर्ममच्च निराभासो निरामयः जगन्मोहकधर्मी च दिग्वस्त्रो दिक्पतीश्वरः कल्कीम्लेच्छ प्रहर्ता च तुष्टनिग्रहकारकः धर्मप्रतिष्ठाकारी च चतुर्वर्ण्यविभागकृत् युगान्तको युगाक्रान्तो युगकृत् युगभासकः कामारिः कामारी च निष्कामः कामितार्थः भर्गो वरेण्यं सवितुः शाज्ञे वैकुण्ठमन्दिरः हयग्रीवः कैटभारिः ग्राहग्नो गजरक्षकः सर्वसंशयविच्छेद सर्वभक्तसमुच्चकः कपर्दे कामहारी च कलाकाष्ठा स्मृतिर्धृतिः अनादिरप्रमेयौजाः प्रधानः सन्निरूपकः निर्लोपो निःस्पृहो संगो निर्भयो नीतिपारगः निष्प्रेष्यो निष्क्रियः शान्तो निष्प्रपञ्चो निधिर्नयः कर्म्याकर्म्य विकर्मी च कर्मेप्सुः कर्मभावनः कर्माङ्गः कर्मविन्यासो महाकर्मी महाव्रती कर्मभुक् कर्मफलदः कर्मेशः कर्मनिग्रहः नरो नारायणो दान्तः कपिलः कामदः शुचिः तप्ता जप्ताक्षमालावान् गन्तानेता लयो गतिः शिष्टो द्रष्टा रिपुद्वेष्टा रोष्टावेष्टा महानटः रोद्धा बोद्धा महायोद्धा श्रद्धवान् सत्याधीः शुभः मन्त्री मन्त्रो मन्त्रगम्यो मन्त्रकृत् परमन्त्रहृत् मन्त्रभृन्मन्त्रफलदो मन्त्रेषु मन्त्रविग्रहः मन्त्राङ्गो मन्त्रविन्यासो महामन्त्रो महाक्रमः स्थिरधीः स्थिरविज्ञानः स्थिरप्रज्ञः स्थिरासनः स्थिरयोगः स्थिराधारः स्थिरमार्गः स्थिरागमः निःश्रेयसो निरीहोऽग्निर्निरवध्यो निरञ्जनः निर्वैरो निरहङ्कारो निर्दम्भो
నిరసూయకः అనంతోనంతబాహురనంతాంఘ్రిరనంతదృక్ అనంతవక్త్రోనంతాంగోనంతరూపో హ్యనంతకృత్ ఊర్ధ్వరేతా ఊర్ధ్వలింగో ఊర్ధ్వమూర్ధ్వో ఊర్ధ్వసేకః ఊర్ధ్వూర్ధ్వాధ్వరక్షీ చ ఊర్ధ్వజ్వాలో నిరాకులः బీజం బీజప్రదో నిత్యో నిదానం నిష్కృతిః కృతిః మహానణియన్ గరిమా సుషమా చిత్రమాలికः సభస్సవృక్నభసో జ్యోతిర్నభస్వాన్నిర్నాభ నభః అభుర్విభుః ప్రభుః శంభుర్మహీయాన్ భూర్భవాకృతిః మహానందో మహాసూరో మహోరాశిర్మహోత్సవः మహాక్రోధో మహాజ్వాలో మహాశాంతో మహాగుణః సత్యవ్రతః సత్యపరః సత్యసంధః సతాం గతిః సత్యేశః సత్యసంకల్పః సత్యచారిత్రలక్షణः అంతఃశరో అంతరాత్మా పరమాత్మా చిదాత్మకः రోచనో రోచమానచ్చ సాక్షి సౌరీ జనార్దనः ముకుందో నందనిష్పందః స్వర్ణబిందుః పురందరः అరిందమః సుమందచ్చ కుందమందారహాసవాన్ చందనారూఢచండాంగో హ్యానందీ నందనందనः అనసూయానందనో త్రినేత్రానందః సునందవాన్ శంఖవాన్ పంకజకరః కుంకుమాంకో జయాంకుశः అంబోజమకరందాఢ్యో నిష్పంకో గరుపంకిలः ఇంద్రచంద్రరథచంద్రోతిచంద్రచంద్రభాసకः ఉపేంద్ర ఇంద్రరాజచ్చ వాగీంద్రచంద్రలోచనः ప్రత్యక్పరాక్పరం ధామ పరమార్థః పరాత్పరः అపారవాక్పారగామో పారావారः పరావరः సహస్వానర్ధదాతా చ సహనః సాహసీ జయీ తేజస్వీ వాయువిశీఖీ తపస్వీ తాపసోత్తమః ఐశ్వర్యోద్భూతికృద్భూతి ఐశ్వర్యాంగ కలాపవాన్ అంబోధి సాయి భగవాన్ సర్వజ్ఞాసామపారగః మహాయోగి మహాధీరో మహాభోగి మహాప్రభుః మహావీరో మహాతుష్టిర్మహాపుష్టిర్మహాగుణః మహాదేవో మహాబాహుర్మహాధర్మో మహేశ్వరः సమీపగో దూరగామి స్వర్గమార్గ నిరర్గళః నగో నగధరో నాగో నాగేశో నాగపాలకः హిరణ్మయః స్వర్ణరేత హిరణ్యాక్షిర్హిరణ్యదః గుణగణ్యః శరణ్యచ్చ పుణ్యకీర్తిః పురాణగః జన్యభృత్ జన్యసన్నద్ధో దివ్యపంచాయుధో వసి దౌర్జన్యభంగః పర్జన్యః సౌజన్యనిలయో లయః జలంధరాంతకో భస్మదైత్యనాశీ మహామనాః శ్రేష్ఠస్రవిష్ణుధాగృష్టో గరిష్టో గరుడధ్వజः జ్యేష్ఠో ద్రడిష్టో వరిష్ఠో ధాగ్రియాన్ ప్రణవః ఫణి సాంప్రదాయకరः స్వామి సురేశో మాధవో మధుః నిర్నిమేష విధిర్వేద బలవాన్ జీవనం బలి స్మార్తా శ్రోత వికర్తా చ ధ్యాతా నేత సమో సమః హోతా పోతా మహావక్తారంతామంతా ఖలాంతకః దాతా గ్రాహయితా మాతా నియంతానంత వైభవః
गोप्ता गोपयिता हन्ता धर्मजागरिता धवः कर्ता क्षेत्रकरः क्षेत्रप्रदः क्षेत्रज्ञ आत्मवित् क्षेत्री क्षेत्रहरः क्षेत्रप्रियः क्षेमकरो मरुत् भक्तिप्रदो मुक्तिदायी शक्तिदो युक्तिदायकः शक्ति युज्यौतिका सृग्वी सूक्तिराम्नाय सूक्तिगः धनञ्जयो धनाध्यक्षो धनिको धनदाधिपः महाधनो महामानी दुर्योधन विमानितः रत्नाकरो रत्नरोची रत्नगर्भाश्रयः शुचिः रत्नसानो निधिर्मौली रत्नाभा रत्नकङ्कणः अन्तर्लक्षोऽनन्तर्भ्यासी चान्तर्ध्येयो जितासनः अन्तरङ्गो दयावां च हन्तर्मायो महार्णवः सरससिद्धरसिकः सिद्धिः साध्यः सदा गतिः आयुःप्रदो महा आयुष्मानर्चिष्मानोषधिपतिः अष्टश्रीरष्टभागो अष्टकुकुभ्याप्त यशोव्रतिः अष्टापदः सुवर्णाभो अष्टमूर्तिश्रीमूर्तिमान् अस्वप्नः स्वप्नगः स्वप्नः सुस्वप्नफलदायकः दुःस्वप्नध्वंसको ध्वस्ता दुर्निमित्तः शिवङ्करः सुवर्णवर्णसम्भाव्यो वर्णितो वर्णसम्मुखः सुवर्णमुखरीतिरसिवध्यातपदाम्बुजः दाक्षायणी वचस्तुष्टो दूर्वासो दृष्टिगोचरः अम्बरीषव्रतप्रीतो महाकृत्तिविभञ्जनः महाविचारकध्वंसी कालसर्पभयान्तकः सुदर्शनः कालमेघश्यामश्रीर्मन्त्रभावितः हेमाम्बुजसरः स्नायी श्रीमनोभाविताकृतिः श्रीप्रदत्ताम्बुजस्रग्वी श्रीकेलिः श्रीनिधिर्भवः श्रीप्रदो वामनो लक्ष्मीनायकच्च चतुर्भुजः सन्तृप्ततर्पितस्थिरस्नातृसौख्यप्रदर्शकः अगस्यस्तुतिसंवृष्टो दर्शता व्यक्तभावनः कपिलार्चिः कपिलवान् सुस्नाताघविपाटनः वृषाकपिः कपिस्वामिमनोऽन्तः स्थितविग्रहः वह्निप्रियोऽर्धसम्भाव्यो जनलोकविधायकः वह्निप्रभो वह्नितेजाः शुभाभीष्टप्रदो यमी वारुणक्षेत्रनिलयो वरुणो वारणार्चितः वायुस्थानकृतावासो वायुगो वायुसंहृतः यमान्तकोऽभिजननो यमलोकनिवारणः यामिनामग्रगण्यच्च संयमी यमभावितः इन्द्रोध्यानसमीपस्थ इन्द्रदृग् विषयः प्रभुः यक्षराट्सरसीवासो अक्षय्य निधिकोशकृत् स्वामितीर्थकृतावासः स्वामिध्येयो अदोक्षजः वराहाद् अष्टतीर्थाभिसेविताङ्घ्रि सरोरुह पाण्डुतीर्थाभिषक्ताङ्गो युधिष्ठिरवरप्रदः भीमान्तकः करुणारूढः श्वेतवाहन सख्यवान् नकुलाभयदो माद्री सहदेवाभिवन्दितः कृष्णशपथसन्धाता कुन्तीस्थितिरतो दमी नारदादिमुनिस्तुत्यो नित्यकर्म परायणः दर्शिता व्यक्तरूपच्च वीणानाद
प्रमोदितः षट्कोटितीर्थचर्यावान् देवतीर्थकृताश्रमः बिल्वामलजलस्नायी सरस्वत्यम्बुसेवितः तुम्बूरुदकसंस्पर्श जनचित्ततमोपः मत्स्यवामनकूर्मादि तीर्थराजः पुराणभृत् चक्रध्येयपदाम्भोजः शङ्खपूजितपादुकः रामतीर्थविहारी च बलभद्रप्रतिष्ठितः जमदग्नसरस्तीर्थ जलसेचनतर्पितः पापापहरिकीलाल स्तुत्नाताघ विनाशनः नभो गङ्गाभिषिक्ति च नागतीर्थाभिषेकवान् कुमारधारातीर्थस्थो वटुवेषः सुमेखलः वृद्धस्य सुकुमारत्वप्रदः सौन्दर्यवान् सुखी प्रियंवदो महाकुक्षिर्इक्ष्वाकुकुलनन्दनः नीलगोक्षीराधार बुर्वाराहचलनायकः भरद्वाजप्रतिष्ठावान् बृहस्पतिविभावितः अञ्जनाकृतपूजावान् आञ्जनेयकरार्चितः अञ्जनाद्रिनिवासच्च मुञ्जकेशः पुरन्दरः किन्निरद्वन्द्वसम्बन्धी बन्धमोक्षप्रदायकः वैकानसमखारम्भो वृषज्ञेयो वृषाचलः वृषाकायप्रभेत्था च क्रीडनाचारसम्भ्रमः सौवर्चलेयविन्यस्तराज्यो नारायणप्रियः दुर्मेधो भञ्जकः प्राज्ञो ब्रह्मोत्सवमहोत्सकः भद्रासुरशिरच्छेद भद्रक्षेत्री सुभद्रवान् मृगयाक्षीणसन्नाः शङ्कराजन्युतुष्टिदः स्थाणुस्थो वैनतेयाङ्गो भावितो ह्याशरीरवान् भोगीन्द्रभोगसंस्थानो ब्रह्मादिगणसेवितः सहस्रार्कच्छटा भास्वद्विमानन्तस्थितो गुणी विक्ष्वक्षेण कृतस्तोत्रः सनन्दनवरीवृतः जाह्नव्याधिनदीसेव्यः सुरेशाध्याभिवन्दितः सुराङ्गनानुच्चपरो गन्धर्वोद्गायनप्रियः राकेन्दुसङ्कासनः कोमलाङ्ग्री सरोरुहा कच्छपप्रदः कुन्दगुल्फकः स्वच्छकूर्परः मेदुर्स्वर्णवस्त्राढ्य कटिदेशस्थमेखलः प्रोल्लसच्छुरिकाभास्वत्कटिदेशः शुभङ्करः अनन्तपद्मजस्थाननाभिर्मौक्तिकमालिकः मन्दारचम्पेयमालीरत्नाभरणसम्भृतः लम्बयज्ञोपवीती च चन्द्रश्रीखण्डलेपवान् वरदोभयदच्छक्रीशङ्कीकौस्तुभदीप्तिमान् श्रीवत्साङ्कितवक्षस्को लक्ष्मीसंश्रितहृत्तटः नीलोत्पलनिभाकारः सोणाम्भोजसमाननः कोटिमन्मथलावण्यचन्द्रिकास्मितपूरितः सुधास्वच्छोर्धपुण्ड्रच्च कस्तूरीतिलकाञ्चितः पुण्डरीकेक्षणः स्वच्छो मौलिशोभा विराजितः पद्मस्थः पद्मनाभच्च सोममण्डलगो बुधः वह्निमण्डलगः सूर्यः सूर्यमण्डलसंस्थितः श्रीपतिर्भूमिजानिच्च विमलाद्याभिसेवितः
संवृतः जगत्कुटुम्बजनित रक्षकः कामितप्रदः अवस्थात्रययान्ता च विश्वतेजस्स्वरूपवान् ज्ञाप्तिर्ज्ञेयो ज्ञानगम्यो ज्ञानातीतः सुरातिगः ब्रह्माण्डान्तर्बहिर्व्याप्तो वेङ्कटाद्रिगदाधरः श्रीवेङ्कटाद्रिगदाधर ॐ नमः इति। एवं श्रीवेङ्कटेशस्य कीर्तितं परमाद्भुतम्। नाम्नां सहस्रं संश्राव्यं पवित्रं पुण्यवर्धनं श्रवणात् सर्वदोषघ्नं रोगघ्नं मूर्च्छनाशनं दारिद्र्यभेदनं धर्म्यं सर्वैश्वर्यफलप्रदं कालाह्यविषविच्छेदि ज्वरापस्मरमञ्जनं शत्रुक्षयकरं राजग्रहपीडानिवारणं ब्रह्मराक्षसकूष्माण्डा भेतालभयभञ्जनं विद्याविलासी विद्यावान् धनार्थे धनवान् भवेत् अनन्तकल्पजीवी स्यादायुष्कामो महायशः पुत्रार्थे सुगुणान् पुत्रान् लभेतायुष्मतस्ततः संग्रामे शत्रुविजयी सभायां प्रतिवादिजित् दिव्यैर्नामाभिरेभिस्तु तुलसीपूजानात् सकृत् वैकुण्ठवासी भगवत्सदृशो विष्णुसन्निधौ क्लहारपूजनानास्मात् द्वितीय इव यक्षराट् नीलोत्पलार्चनात् सर्वा राज्यपूज्यः सदा भवेत् हृत्संस्थितैर्नामाभिस्तु भूयात् दृग्विषयो हरिः वाञ्छितार्थं तदा दत्त्वा वैकुण्ठं च प्रयच्छति त्रिसंज्ञं यो जपेर्नित्यं सम्पूज्य विधिना विभुं त्रिवारं पञ्चवारं वा प्रत्येहं क्रमशो यमे मासादलक्ष्मिना सह स्यात् द्विमासात् स्यान् नरेन्द्रता त्रिमासान् महदैश्वर्यं तत्सम्भाषणं भवेत् मासं पठान्योन्यकर्ममूर्तिं च समवाप्नुयात् मार्गभ्रष्टश्च सन्मार्गं गतस्वः स्वं स्वकीयकम् चाञ्चल्यचित्तो चाञ्चल्यं मनस्स्वास्थ्यं च गच्छति आयुरारोग्य ऐश्वर्यं ज्ञानं मोक्षं च विन्दति सर्वान् कामनावाप्नोति शाश्वतं च पदं तथा सत्यं सत्यं पुनः सत्यं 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 न संशयः। श्रीब्रह्माण्डपुराणे वसिष्ठनारदसंवादे श्रीवेङ्कटाचलमहत्ये श्रीवेङ्कटेशसहस्रनामस्तोत्राध्यायः समाप्तः।